अथ समिदाधानम् शुक्लाम् वरदरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवतनम् ध्यायेत् सर्वविघ्नोपशान्तये ओम्भूः ओं भुवः ओं स्मः ॐ महः ॐ जनः ॐ तपः ओं सत्यं ॐ तत्सविदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ ओमापो ज्योतिरमृतं ब्रह्मभूर्भुवस्वरो ममोपात्त समस्तदुरिदक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं प्रातः समिदाधानं करिष्ये इति सङ्कल्प्य अप उपस्पृश्य दक्षिणत प्राची रेखा मुल्लिख्य तदारंभाद उदीची तदवसा प्राची मध्ये प्राची तद्यु शकल निरश अग्निपधा स्वाहा प्रज्वाल्य परिशेचनम् देव सविद प्रसुवैज्ञं रसुवैज्ञपतिं भगाय दिव्योगंधरभक्केतपो केतन नपुनातो पादस्पति हि वाचन्न स्वदतो इति मन्त्रेणा अग्निम पयोक्ष्या पंचसमिधा अग्नये उत्तरतो निधाय एकां समिधा मादाय अग्नये समिधमाहर्षम गृहते जातवेदसे यथा त्वमग्ने समिधा समिद्ध्यसे एवम अहम् आयुषा पर्चसा सन्या मेघय प्रजया प्रजया पशु ब्रह्मवर्चस धन अन्नाद्यन समेधिशीय स्वाहा इत्याधाय अग्नय भूस्वाहा अग्नय इदं भुवः स्वाहा वायवैदं स्वस्वाहा सूर्याय इदं भूर्भुवस्वस्वाहा प्रजापतय इदं परिषेचनं देवसवितप्रासादीः यज्ञं प्रासावीः यज्ञपतिं भगाय दिव्यो गन्धर्भः केतपोः केतन्नो अभावीत् वाचस्पतिः वाचन्नः अस्वादीत् इति अग्निं पर्युक्ष्य वामदेव्यं गायेत् ॐ काय ओ ती सदा वृध सखा औह कयासचायिष्ठयौ इम्मा वार्तो

भि षुणा साखीना आविता जरायतृणा औह सतां भवा स्यौः हिम्मा तायो स्वाहा अग्न्युपस्थानं करिष्ये अग्नये नमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशन यद्धुतु माया दिपूर्णम ददस्तु मे प्रायताशेषा तपकर्मात्मका वै यमशेषाण कृष्णनुस्मरण वरमिवाद आंग्रि बारहस्पत्य भारद्वाज तेारशेय प्रबरा भार्वाज गोत्राखाध्यायी द्राह्यायण सूत्र कृष्णर्मा भो अभिवाद नमस्कारः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावाद् करोमि यद्यत् सकलम्बरस्मै नारायणायेति समर्पयामि किञ्चिते भस्म गृहीत्वा वामहस्ते निधाय त्रियायषं जमदग्नेह कश्यपस्य त्रियायषं अगस्त्यस्य त्रियायषं यद्देवानाम त्रियायषं तन्मे अस्तु त्रियायषं इति दक्षिणानामिकया जलीनालोढ्या तयैव ಬ್ರಹ್ಮಬಿಂದುರಸಿ ಲಟೇ ಅಮೃತಬಿಂದುರಸಿ ನಾಭೋ ಆಯುರ್ವಿಂದಿರಸಿ ಉರಸಿ ಆರೋಗ್ಯಬಿಂದುರಸಿ ಕಂಠೆ ಶ್ರೀಬಿಂದುರಸಿ ದಕ್ಷಿಣಾಂಸ ಸನಾಬಿಂದುರಸಿ ಸವ್ಯಾಂಸೆ ಸರ್ವಾನ್ ಕಾಮನ್ ಬಿ ಪೃಷ್ಠೇಸೆ ಸೌಭಾಗ್ಯಬಿಂದುರಸಿ ಕಂಠಸ್ಥ ಕಂಠಸ್ ಪಶ್ಚಾ ಭಾಗೇ ಸ್ವಸ್ತಿ ಮೂರ್ಧ್ನ ಭಸ್ಮ ನಿದ श्रद्धा मेधा यश प्रज्ञा विद्यां बुद्धि श्रीअम बल आयुष्यम तेज आरोग्यम देहि मे हव्यवाहन हव्यवाहन ओ नम नमस्कार सबद